दुर्वासः सुरवनिद आप्त दिव्यमाल्यं शक्राय स्वयम् उपदाय तत्र भूयः नागेन्द्र प्रतिमृदिते शशाब शक्रं का चान्दिः त्वद् इदर देवतांश्च जानाम् दुर्वासासुरवनिदाप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूया नागेन्द्रप्रतिमृदिते शशाब शक्रं का चान्दी त्वदितर देवतांश्च जानाम् शापेन प्रदितजरे अध निर्जरेन्द्रे देवेषु अपि असुरजितेषु निष्प्रभेषु सर्वाद्याः कमलजम् एत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तम् आहुः शापेन प्रदितजरे धनुर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु सर्वाद्या कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमाभू ब्रह्माद्यै स्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरद पुरः परेण दाम्ना हे देवा दिविजकुलैः विदाय सन्तिं पीयूषं परिमदद इति पर्यशाह त्वम् ब्रह्माद्यै स्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरपरेण दाम्ना हे देवा दिविजकुलैर्विदाय सन्तिं पीयूषं परिमददेति पर्यशास्तुम् सन्तानं कृतवती दानवैः सुरौगे मन्तानं नयति मदेन मन्दराद्रिं भ्रष्टे अस्मिन् बदरम् इव उद्वहन् गगेन्द्रे सद्यः त्वं विनिहितवान् पयपयोधौ सन्तानं कृतवती दानवै सुरौगे मन्तानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् गगेन्द्रे सद्यस्त्वं विनिहितवान् पयपयोधौ आदाय द्रुतम् अध वासुकिं वरत्राम् पादोदौ विनिहित सर्वबीजजाले प्रारब्धे मदनविधौ सुर असुरैः तैः सुरासुरैः तैः व्याजाद् त्वं भुजगमुखेः अगरोः सुरारीन् आदाय द्रुतमदवासुकिं वरत्रां पादोधौ विनिहित सर्वबीजजाले प्रारब्धे मदनविधौ सुरासुरैस्ते व्याजात्वं भुजगमुखे अगरो सुरारीन् क्षुब्धाद्रौ क्षुभित जलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतः निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमडतनुं कठोरपृष्ठाम् क्षुब्धाब्धौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमडतनुं कठोरपृष्ठाम् वज्रादि स्थिरतरकर्परेण विष्णो विस्ताराद्
परिगतलक्षयोजनेन अम्भोदेः कुहरगदेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनादम् उन्निनेध वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोदे कुहरगदेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनादमुन्निनेद उन्मग्ने स्लडिति तदा धराधरेन्द्रे निर्मेदुः दृढम् इह सम्मदेन सर्वे आविश्य दिदयगणे अपि सर्पराजे वैवश्यं परिशमयन् अविवृतः तान् उन्मग्ने स्लडिति तदा धराधरेन्द्रे निर्मेधोर्दृढमिह सम्मदेन सर्वे आविश्य दिदयगणेऽपि सर्पराजे वैवश्यं परिशमयन् अविवृतस्तान् उद्धाम भ्रमणजव उन्नमद गिरीन्द्र न्यस्त एग स्थिरतर हस्तपङ्कजं त्वाम् अभ्रान्ते विधि गिरिशादयः प्रमोदाद उद्भ्रान्ता नुनुवुः उवात्त पुष्पवर्षाः उद्धाम भ्रमणजवोन्नमद्गिरीन्द्र न्यस्तैगस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदाद उद्भ्रान्ता नुनुवुरुवात्त पुष्पवर्षा दैत्यौगे भुजगमुग अनिलेन तप्ते तेन एव त्रिदशकुले अपि किञ्चिद् आर्ते कारुण्याद् तव किल देव वारिवाः प्रावर्षन् अमरगणान् न दैत्यसङ्खान् दैत्यौगे भुजगमुगानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाः प्रावर्षन् अमरगणान् न दैत्यसङ्गान् उद्भ्राम्यद् बहुतिमि नक्र चक्रवाळे तत्र अब्धौ चिरमदिते अपि निर्विकारे एकः त्वं करयुग कृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् उद्भ्राम्यद्बहुतिमि नक्रचक्रवाळे तत्राब्धौ चिरमदितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजा सम्राजन् पवनपुरेश पाहि रोगात्